కార్యక్రమంలో భాగంగా గురుపాదుకా స్తోత్రంతో ఇప్పుడు ప్రారంభిద్దాం. మారుతి సిస్టర్స్, శంకర్ అన్నపూర్ణ గారిలో బృందం ఇప్పుడు దాన్ని వినిపిస్తారు. సంచితమవ్యయం పరమ ప్రకాశమగోచరం వేదవర్జితమప్రమేయమనంతమాచమకల్మషం నిర్మలం నిగమాంతమద్వయమప్రతర్క్యమబోధకం ప్రాతరే మహిమానసే గురుపాదుకాద్వయమాశ్రయే. నాద బిందు కళాత్మకం దశనాద వేద వినోదకం మంత్రరాజ విరాజితం నిజ మండలాంతర భాసితం పంచవర్ణమఖండమద్భుత మాదికారణమచ్యుతం ప్రాతరే భగిమానసే గురుపాదుకాద్వయమాశ్రయే. వ్యోమవద్భగిరంతరస్థితమక్షరం నిఖిలాత్మకం కేవలం పరిశుద్ధమేకమజన్మహి ప్రతిరూపకం బ్రహ్మతత్వ వినిశ్చయం నిరతానుమోచ సుబోధకం ప్రాతరే మహిమానసే గురుపాదుకాద్వయమాశ్రయే. బుద్ధిరూపమబుద్ధికం స్థితయైకకూట నివాసినం నిశ్చలం నిరత ప్రకాశక నిర్మలం నిజమూలకం పశ్చిమాంతర ఖేళనం నిజ శుద్ధ సంయమి గోచరం ప్రాతరే మహిమానసే గురుపాదుకాద్వయమాశ్రయే. రుద్గతం విమలం మనోజ్ఞ విభాసితం పరమాళుకం నీలమధ్య సునీల సన్నిభమాది బిందు నిజాంశుకం సూక్ష్మకర్ణిక మధ్యమస్తి విద్యురాజి విభాసితం ప్రాతరే మహిమానసే గురుపాదుకాద్వయమాశ్రయే. పంచపంచవృషీకదేహమనచతుష్కపరస్మరం పంచభూత సకామ షట్క సమీర శబ్దముఖేతరం పంచకోశ గుణాత్రయా సమస్త ధర్మ వినక్షణం ప్రాతరే మహిమానసే గురుపాదుకాద్వయమాశ్రయే. పంచభూతసులక్షదర్శన భావమాత్రనిరూపణం విద్యుదాదిదగద్ధగత్రిరుద్రవినోద వివర్ధనం చిన్ముఖాకరవర్తినం వినసద్విలాసమమాయకం ప్రాతరే మహిమానస గురుపాదుకాశ్రయమాశ్రయే. పంచవర్ణరురిద్విచి విశుద్ధ తత్వ విచారణం చంద్రసూర్య చిదగ్నిమండల మండితం ఘన చిన్మయం చిత్కళా పరిపూర్ణమ చిత్త స్వాధి నిరీక్షణం ప్రాతరే మహిమానస గురుపాదుకాద్వయమాశ్రయే. హంసచార్మఖండనాదమనేకవన్నమరూపకం శబ్దజాలమయం చరాచర జంతుదేహ నివాసినం చక్రరాజమనాథోద్భవ ఏకవన్నమదపరం ప్రాతరే మహిమానసే గురుపాదుకాద్వయమాశ్రయే. జన్మ కర్మ విలీన కారణ
हेतुभूतमभूतकं जन्म कर्म निवारकं रुचिपूरकं भवतारकं नामरूप विवर्जितं निजनायकं शुभदायकं प्रातरे महिमानसे तप्त काञ्चन दीप्यमानमगाढुमात्रमरूपकं चन्द्रिकान्तरतारकैरमुज्ज्वलं परमास्पदं नीलनीलदमज्जमस्ति विद्युदादिविभासितम् प्रातरे भगिमानसे गुरुपादुकाद्वयमाश्रये स्थूल सूक्ष्म सकारणात् खेलनं परिपालनं विश्वतैजस प्राज्ञतेजसमन्तरान्तनिजांसुकं सर्वकारणमीश्वरं नितनान्तराणविहारम् प्रातरे भगिमानसे गुरुपादुकाद्वयमाश्रये प्रातरे भगिमानसे गुरुपादुकाद्वयमाश्रये प्रातरे भगिमानसे गुरुपादुकाद्वयमाश्रये भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति तनीयां सम्भांसु तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं वगच्चेनौ शौरिः कथमपि सहस्रेण शिरसां हरसंशुद्धेनं भजति भसितो धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तवकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्टा मुररिपुवरागस्य भवति त्वदन्यपाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनय भयत्रातु दातु फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजन सौभाग्यजननी पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेखेन वपुषा मुनीनामप्यन्त प्रभवति हि मोहाय महतां धनुपौष्पं मौर्णि मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते प्रणत्काञ्चीदाम करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणापाशं शृणिमपि दधाना करतलै पुरस्तादास्थान पुरमधितुरावो पुरुषिका सुधा सिन्धो मध्ये सुरविटपि वाटी परिवृते
मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्य कतिचन चिदानन्दलहरीं महीमूलाधारे कमपि मणिपूरे हुतवगं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽभिभ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सगरगसि पत्या विहरसे सुधाधारासारे चरणयुगणान्तर्विगलितै प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय मगसः अवाप्य स्वां भूमिं भुजगनिभमज्जुष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठे शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रित्रिवलया त्रिरेकाभिः सार्धं तव शरणकोणा परिणत तदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुख्य अमरललनायान्ति मनसा तपोभिदुष्प्रापाम् अपि गिरिशसायुज्य पदवीं नरं वर्षीयांसं नयनविरसौ नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्ध कुचकलसविश्वस्तसिचया हठात्कृच्यत्काञ्चो विगलितदुकूलयुवतयः चितौ षट्पञ्चाशत् विषमधिकपञ्चाशदुदके हुतासे द्वाषष्टि चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरितिये मयूखास्तेषामप्युपरि तव पादभुजयुगम् शरज्योत्स्ना शुद्ध शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्ष मधुरीणा फणितयः कवीन्द्राणां चेत कमलवनबालातपरुचिं भजन्ते ये सन्त कतिचितरुणामेव भवति विरिञ्चि प्रेयस्य तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाच शशिमणिसुलभङ्गरुचिभिः वसिन्याद्याभीष्टां सगजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति मगतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरै तनोच्छायाभिस्ते तरुणतरणी श्रीचरणिभिः दिवं सर्वमुर्वीं अरुणिमणिमग्ना स्मरति यः भवन्त्यस्य त्रस्य वनहरिणशालीननयना सहोर्वस्य वस्य कति न गीर्वाणगणिका मुखं बिन्दुं कृत्वा भुजयुगमतस्तस्य तदधो
हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्य संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगां किरन्ति मङ्गेभ्य किरणनिकुरुम्बामृतरसं रुदित्वा मादते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव जरक्लुष्टान् दृष्ट्वा सुखयति सदा धारसिदया तटिल्लेखा तन्वी तपनशशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि तवलानां तव कलां महापद्माटव्या मृदितमलमायेन मनसा महान्तपश्यन्तो दधति परमाह्लादलहरीं भवानी त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं स्वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के वृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते दाता हरिरवतिरुद्धक्षपयते तिरस्कुर्वन्नेत स्वमपि स्वपुरीशस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य चलचलितयो भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भले पूजा पूजा तव चरणयोर्या विरचिता तदा हि तत्पादो वहनमणिपीठस्य निकटे स्थिता हेते शश्वत् मुकुलितकरोक्तं समकुटा विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासु भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सती तत्पतिरसौ जपो जल्पशिल्प सकलपमिमुद्रा विरचना गतिप्रादक्षिण्य क्रमणमसनाजावृतिविधिः प्रणामः संदेश स्वतममिलमात्मार्पणदृशा सपर्यापर्याय तव भवतु यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमकाद्यादिविशदः कराळं यक्षेण कबलितवत कालकलना न शम्भोस्तन्मूलं तव जननिताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरकैटभभिदः कठोरे कोटीरे कलसि जगिजम्भारिमकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याव्युत्थाने तव परिजनोतिर्विजयते स्वदेहो भूताभिगुणिभिरणिमाज्याभिरभितो निषेवे नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्नि विरचयति नीराजनविधिं
चतुष्षष्ट्यातन्त्रे सकलमभिसन्धाय भुवनं स्थितस्तत्तसिद्धि प्रसव परतन्त्रे पशुपतिः पुनस्तन्निर्बन्ध अखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्ति काम क्षितिलधर विक्षित किरणः स्मरोऽहं सशक्र तदनु च परमारहरयः अमीहृल्लेखाभि त्रिषुभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवतां स्वरं योनिं लक्ष्मी त्रितयमिदमादौ तव मनो विनायैके नित्ये निरवधि महाभोगरसिका